ये पांच विशेष आशीर्वाद मंत्र हैं ब्राम्यं पुण्यं महर्यच्च श्रष्ट उपादन कारकं वेदवृक्षो भवद नित्यं तत्पुण्याहं भृवन्तु नः भो ब्राह्मणः मयंश कुटुंबिने महाजनां नमस्कारवाणाय आशीर्वादन अपेक्षाणाय मया क्रियामानस्य संकल्पित कर्मणः पुण्यहं भवन्तो ब्रुवन्तु अस्तु पुण्यहम् ॐ पुनन्तु मा देवजनाः पुनन्तु मनसाधियः पुनन्तु विश्वाभूतानि जातवेदः पुण्यहि मां पृथिव्याम् उद्धृतायां तु यत्कल्याणं पुराकृतं ऋषिभिः सिद्ध तत्कल्याणं ब्रुवन्तु नः भो ब्रह्मणः मया सङ्कल्पितकर्मणिः कल्याणं भवन्तो ब्रुवन्तु आस्तु कल्याणम् ॐ जथे मां वाचं कल्याणी मा वदानि जनेभ्यः ब्रह्मराजन्याभ्या गुं शूद्राय चार्जाय च स्वाय चारणाय च प्रियो देवानन दक्षिणा ये दातुर्ह भूय समय मे काम समृद्धता मुपमादो नमतु सागर से यथा वृद्धि महालक्ष्मी कृता संपूर्ण सुप्रभावाच तां चरिद्धि ब्रुवंतु संकल्पित कार्य हृदय वृद्धि रिद्धि भवंतु ब्रुवंतु कर्म रिद्यता मह ओम सत्रस्य रिद्धिरस्य गन्नम ज्योतिरमृता अभूम दिवं पृथिव्या अद्या अरुहा मा विदाम देवांत स्वर्ज्योति स्वस्तस्य विनाशाख्य पुल्य पुण्य कल्याण विनायकं प्रियानित्यं ं च स्वस्तिं ब्रुवन्तु नः अस्मिन् कर्मणिः स्वस्ति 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 भवन्तु ब्रुवन्तु आयुष्मते स्वस्तिः ॐ मा स्वस्ति न इन्द्रो भ्रदर्शवाहं स्वस्ति नः पूका विश्ववेदाः स्वस्ति नस्ता अरिष्टेमिः स्वस्ति नो बृहस्पति दधातु समुद्रमथनाजाता जगदानन्दकारिकां हरिप्रिया च मंगल्या तां श्रियं च ब्रुवन्तु नः अस्मिन् कर्मणे श्रीः अस्तु इति भवन्तु ब्रुवन्तु अस्तु श्रीः ॐ मनसः काम मकूति वाच सत्यमशीय पशूनागौरूपम रसोजस श्रीशयता मयि स्वाहा इशीर्वाद अभिषेके पत्नी वा अभिषेक अभिषेकमंत्र ॐ पयः प्रतिम्यां पय ओखदे खु पयो दिव्यान्तरिक्षे पयोदः पयस्वती प्रतिशन्तु मयम् ॐ पञ्च नद्य सरस्वतीमपि सरस्वती तु वाञ्झला सोदेशे भवत्सरितः ॐ वरुणस्योतं भनमसि वरुणस्य स्तम्भसर्जनीस्थो वरुणसरितसदन्यसि वरुणसरितसदनमसि वरुणसरितसदनमासीद ॐ पुनन्तु मा देवजनाः पुनन्तु मनसाधियः पुनन्तु विश्वाभूतानि जातवेदः पुनेहि माम् ॐ देवस्य त्वा सवितु प्रसवे अश्विनोर्बाहुभ्याम् उष्णोमस्ताभ्यां सरस्वत्ये वाचो जन्तुर्जान्त्रे ददामि बृहस्पतिष्ट वा साम्राज्येन विखिञ्चाम्यसोम् ॐ देवस्य त्वावितुः प्रसवे अश्विनोर्बाहुभ्यं उष्णोऽस्ताभ्यां सरस्वते वाचो जन्तुर्जन्तेणाग्नेः साम्राज्येनाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां उष्णो हस्ताभ्याह्मम् अश्विनोर्विखजेन तेजसि ब्रह्मवर्चसाया विखिञ्चामि सरस्वत्यै विखजेन वीर्याय नान्द्याय ना विखिञ्चामिन्द्रसिण ध्रियेण ना ना बलायश्वे जशसे अभिखिञ्चामि ॐ विश्वानि देव सवितर्दुरितानि परासुवं जभद्रन् तन्न आसुव ॐ दाम च ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवजज्ञं प्रावान्तु नः शुभे त्वं जविष्टदाशुपो नमः पाहि षणुदे गिरः रक्षातोकमुतद्मना ॐ अन्नपते अन्नस्यो न देयनमिव सूक्ष्मिणः प्रप्रदातारन्तारिक ओर्जन् देहि द्विपदे चतुःपदीं ॐ द्युः शान्तिरान्तरिक्षकं शान्तिः पृथिवी शान्तिराप शान्तिरुखदय शान्ति वनस्पतयः शान्तर्विष देवाः शान्तिब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि ॐ यतो यत समीहसि ततो नु अभयं कुरु शाण्णः कुरु प्रजाभ्यो भयान्नः पशुभ्यः ओम शांति शांति शांतिर्भवतु सर्वरिष्ट शांतिर्भवतु सर्वोपद्रव शांतिर्भवतु अमृताभिषेकोस्तु अस्तु अमृताभिषेक यह स्नान के टाइम में भी इनका उपयोग किया जा सकता है